अथ श्रीलितासहस्रनामस्तोत्रम् ॐ श्रीमाता श्रीमहारादी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता ॐ ह्रीं श्रीं श्रीमात्रे नमः ॐ श्रीमहाराज्ञै नमः ॐ श्रीमत्सिंहासनेश्वर्यै नमः चिदग्निकुण्डसम्भूतायै नमः ॐ देवकार्यसमुद्यतायै नमः उद्यभानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला ॐ उद्यभानुसहस्राभायै नमः ॐ समन्वितायै नमः ॐ रागस्वरूपपाषाढ्यायै नमः ॐ क्रोधाकाराङ्कुशोज्ज्वलायै नमः मनोरूपेक्षु कोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूर ब्रह्माण्डमण्डला मनोरूपेक्षुको दण्डायै नमः ॐ पचतन्मात्रसायकायै नमः ॐ निजारुणप्रभापूर मज्ज ब्रह्माण्डमण्डलायै नमः चम्पकाशोकपुन्नाग सौगन्धिकलसकचा गुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता ॐ चम्पकाशोगपुन्नाग सौगन्धिकलसत्कचायै नमः ॐ कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डितायै नमः अष्टमी कलंकाभ, दलितस्थलशोभिता मुखचन्द्रकलङ्काभ ओ अष्टमीचन्द्रविभ्राजदलितस्थलशोभितायै नमः ॐ मुखचन्द्रकलङ्काभमृगनाभिविशेषकायै नमः